श्रीगुरुभ्यो नमः। श्रीरामस्य प्रातः स्मरणम्। प्रातः स्मरामि रघुनाथमुखारविन्दं मन्दस्मितं मधुरभाषि विशालभालं कर्णावलम्बिचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दं रक्षोगणाय भयदं वरदं निजेभ्यः यद्राजसंसदि विभज्य महेशचापं सीताकरग्रहणमङ्गलमापसद्यः प्रातर्नमामि रघुनाथपदारविन्दं वज्राङ्कुशादिशुभरेखिशुभावहं मे योगीन्द्रमानसमधुव्रतसेव्यमानं सपापहं सपदि गौतमधर्मपत्न्याः प्रातर्वदामि वचसा रघुनाथनाम वाग्दोषहारिसकलं समलं निहन्ति यत्पार्वती स्वपतिना सह भोक्तुकामा प्रेत्या सहस्रहरिनाम समं जजाप प्रातःश्रये श्रुतिनुतां रघुनाथमूर्तिं नीलाम्बुजोत्पलसितेतररत्ननीलाम् आमुक्तमौक्तिकविशेषविभूषणाढ्यां ध्येयां समस्तमुनिभिर्जनमुक्तिहेतुं यः श्लोकपञ्चकमिदं प्रयतः पठेत् नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम्। शुभम्।